ॐ श्रीगणेशाय नमः। हनुमते नमः। हनुमदष्टकम्। वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः। आनीयतं त्वमकरो प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनत्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां। हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वां। श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम्। जानाति को न भुवि सङ्कटमोचनत्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वां। सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम्। एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्ताङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्। वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः। आनीयतं त्वमकरो प्रभुमार्तिहीनं
जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयञ्जनकजा स्थितिमीशवर्यम् सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररीक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम् श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे खरारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनम् जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयञ्जनकजा स्थितिमीशवर्यम् सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् ररीक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम्
श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे करारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिह यत्त्वया कानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतम् कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनम् जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यम् सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम् श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे करारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य
देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिह यत्त्वया कानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतम् कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रातुर्भयादवसदद्रिवरे कपीसः शापान्मुनेरघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनम् जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यम् सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम् श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे करारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिह यत्त्वया कानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं
ददनुत्तमं सुकवे भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनत्वां विज्ञापयञ्जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपुं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वां श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे करारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वां सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवे भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनं
जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यम् सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम् श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे खरारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिह यत्त्वया कानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतम् कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनम् जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यम् सीता विमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम्
श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे खरारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणत्वाम् सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम् वीरत्वमादितरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवैस्तुतैस्तमवमोच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरो प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनत्वाम् विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् रक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनत्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्प्य रघुनन्दननामयुक्ताम् हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनत्वाम् श्रीलक्ष्मणनिहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनत्वाम् युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रतनां मुमुहे खरारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनत्वम् जानाति को न भुवि सङ्कटमोचनत्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य
देव्यै प्रदातुमनसं त्वहि रावणत्वां सैन्यान्वितं निहितवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम् वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्ताङ्गगुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम् हनुमदष्टकमेतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्।